पुत्रास्ते तदपि च न जाने विलपनम् परं जानम् मादस्त्वदनुसरणम् त्वेषहरणम् विधेरज्ञानेन द्रविणविरहेणालसतया विधेया शक्यत्वात्तव चरणयोर्याच्युतिरभूत् तदेदक्षन्तव्यम् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्याम् पुत्रास्ते जननि भवः सन्ति सरलाः परं तेषाम् मध्ये विरलतरलोऽहम् तव सुतः मदीयोऽयम् त्यागः समुचितमिदम् नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचिता नवादत्तम् देवी द्रविणमपि भूयस्तव मया तथापि त्वम् स्नेहम् मयि निरुपमम् यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्त्वा देवा विविधविधसेवा कुलतया मया पञ्चाशीतेरकिमलपितमसुदीनेतु वयसि इदानीं चेन्मातस्तव यदि कृपादापि भविता निरालम्बो लम्बोदरनि जननं यामि शरणम् स्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्को रङ्गो विरहति चिरङ्गो दिगनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदम् जनक्को जानीते जननि जपनीयं जपविधौ चिताभस्मालेपो गरलमशनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहाच्छापि न पुनः अतस्त्वां संयाते जननि जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानि इति शंकराचार्य विरचितम् देवी अपराध क्षमा स्तोत्रम् संपूर्णम् तद्देव वंदे तमच्युतम् अंदर కూడా చెప్పాలమ్మా सहस्राणि क्रियन्ते अहर्निशम् मया पुत्रोऽयम् इति मां मत्वा क्षमस्व परमेश्वरी आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तु मे अज्ञान विस्मृते भ्रान्त्या यन्योन्य अधिकं कृतं विपरीतं च तत्सर्वं क्षमस्व परमेश्वरी यदक्षर अतभ्रष्टं मात्रा हीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी महाकाली महालक्ष्मी महासरस्वत्यात्मिकाय जगदम्बाय श्री राजराजेश्वरी स्वरूपिण्ये दुर्गा परमेश्वरी देवताभ्यो नमो नमः गीतात्नापूर्वक नमस्कारान् समर्पयामि। ఇప్పటి వరకు ఈ నవరాత్రుల్లో మీకు తెలిసి తెలవకుండా ఏమైనా తప్పులు జరిగినట్లయితే పూజా సమయంలో కానీ లేదా అభిషేక సమయంలో కానీ కుంకుమార్చన సమయంలో కానీ అన్నదాన సమయంలో కానీ యజ్ఞ సమయంలో కానీ ఏ సమయంలో అయినా సరే తెలిసి తెలవకుండా జరిగిన తప్పులను క్షమించి మాకు మంచిగా ఆశీర్వదించండి, మా యొక్క మనోవాంఛను తీర్చండి అని చెప్పేసి అమ్మవారికి మనసులో నమస్కారం చేసుకొని ఆ తర్వాత అమ్మవారి పైన అక్షంతలు వేసి నమస్కారం చేయండి। बोल भवानी माता की।